वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः हार्दं स्वागतं समर्पयामः। मम नाम जय रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरस्य स्त्रीप्रत्यय प्रकरणम् अव्ययभाव प्रकरणं च समाश्रित्य दशमं पत्रं प्रवर्तते। तत्र अव्ययभाव समास प्रकरणे समर्थः पदविधिः इति सूत्रार्थविचारः इत्यंशम् आश्रित्य द्वितीयः पाठः प्रचलति। नाम अतीते पाठेपि समर्थः पदविधि सूत्रार्थविचारे कृतः, सम्प्रति स एव तत्र पुनः तत्सूत्रार्थे एव अनुवर्तिष्यते। अस्य पाठस्य मुख्याः अंशाः भवन्ति यथा प्रस्तावना, उपोद्घातः, समासादौ अजहत्स्वार्थैव वृत्तिः जहत्स्वार्था वृत्तिः नैव भवति इति निरूपणम्। नेदम् अधिकारसूत्रं समर्थः पदविधिः इति किन्तु परिभाषासूत्रमिति प्रतिपादनम्। अलौकिकविग्रहवाक्यावस्थायामेव एकार्थी भावः न तु समाससंज्ञायाम् इति विशदीकरणम्। ततः अस्य सूत्रस्य सार्थक्यम् इत्येवमाद्याः अंशाः अत्र प्रामुख्यं वहन्ति। अतीते पाठे पदविधिः इत्यत्र श्रूयमाणः विधिशब्दः नाम वीत्युपसर्गपूर्वकात् डुधाय् धारणपोषण इत्यस्मात् धातोः उपसर्गे घोः इति सूत्रेण किप्रत्यये कुर्ते सत् निष्पन्नः विधिशब्दः कर्मार्थकः न तु भावार्थकः। तथा च विधीयते असौ इति विधिः इति कर्म एव तत्र अर्थः इति निरूपितम्। एवं पदानां विधिः पदविधिः इत्यत्र पदानाम् इति षष्ठी विभक्ति श्रूयते। षष्ठीशेषे इति सूत्रेण सा षष्ठी, अतः पदानां विधिः पदविधिः इत्यत्र शेषषष्ठ्यन्तेन समासः इत्यर्थः प्रतिपादितः। एवं स्थिते पदविधिः इत्युक्ते पदसम्बन्धी विधिः इत्येव न अर्थः, किन्तु पदसहचरितोऽपि विधिः पदविधिः इत्यर्थः स्वीक्रियते। अत एव सनादीनामपि तत्र पदविधित्वं सिद्ध्यति। नाम धातोः कर्मणसमानकर्तृगादाच्छायां वा इत्यादिभिः सूत्रैः विहिताः ये सनादयः तेषामपि पदविधित्वम् अभीष्टं सिद्ध्यति इति निरूपितम्। एवं स्थिते अत्र सूत्रे सामर्थ्यं नाम एकार्थी भावरूप एव स्वीक्रियते, न तु व्यपेक्षारूप सामर्थ्यं। कुतः इत्युक्ते राजपुरुषादौ वृद्धस्य इत्यादीनां विशेषण अन्वय वारणाय अत्र वृत्तौ एकार्थी भाव एव स्वीक्रियते। विग्रहे तु तत्र विग्रहवाक्ये तु व्यपेक्षारूप सामर्थ्यं स्वीक्रियते। एवं स्थिते देवदत्तस्य गुरुकुलम् इत्यत्र सापेक्षत्वात् असामर्थ्यमेव किल, कथं सामर्थ्यं सामर्थ्याभावे कथं वा समासः इति चेत् गमकत्वात् समासः नाम शिष्टप्रयोगात् समासः इति निरूपितम्। अस्मिन् अवसरे अभेदैकत्वसंख्या इति कैयट मतानुसारेण कश्चन पदार्थविशेषः अङ्गीकृतः वैयाकरणैः। नाम राजपुरुषः इत्यादौ राजपदं यद्वर्तते तत्र संख्यात्वेन संख्यायाः भानं भवति, न तु एकत्वद्वित्वत्रित्वादिन। विग्रहे तु राज्ञः पुरुषः राज्ञोः पुरुषः राज्ञां पुरुष इति संख्यायाः भानं विशिष्य यथा भवति तद्रीत्या अत्र न भवति इति निरूपितं। तत्र यथौषधरसाः सर्वे इत्य कारिकापि तत्र प्रमाणतया दर्शिता। तदनन्तरं दीक्षितादिमतरीत्या राजपुरुषादि वृत्तौ समुदाये एव शक्तिः अवयवास्तु सर्वात्मा निरर्थकः इति निरूपितं। नागेशसिद्धान्ते तु अवयवशक्तिः सहकृतसमुदाये शक्तिः इति निरूपणम् इत्येवमाद्याः अंशाः अतीते पाठे विस्तरेण चर्चिताः। सम्प्रति अस्मिन् पाठे समासादिवृत्तौ नाम कृद्वृत्तौ, तद्धितवृत्तौ, समासवृत्तौ, एकशेषवृत्तौ, सनाद्यन्तधातुवृत्तौ च न जहत्स्वार्था वृत्तिः किन्तु अजहत्स्वार्थैव वृत्तिः समाश्रेणीया इति नागेशमतस्य निरूपणम्। अस्मिन् अवसरे
तत्र जहत्स्वार्थावृत्तिरेव स्वीक्रियते इति यैः दीक्षितकौण्डभट्टादिभिः प्रतिपादितं तेषां मतस्य निराकरणं यत्र अवयवार्थविरुद्धः समुदायार्थः तत्रैव जहत्स्वार्थावृत्तिः समाश्रियते तदर्थादृशब्देषु राजपुरुष इत्यादौ वृत्तौ तु अजहत्स्वार्थ एव इति प्रतिपादनं तदनन्तरं समर्थसूत्रं नाम समर्थः पदवीति सूत्रं परिभाषासूत्रमेव भवति न त्वधिकारसूत्रत्वम् इति एवम् अलौकिके विग्रहवाक्ये एव एकार्थी भावः न तु समाससंज्ञायामित्यत्र भाष्यप्रामाण्यं ततः समर्थः पदवीति सूत्रस्य विस्तरेण प्रयोजनानां विचारः इत्येवमाद्याः अंशाः अस्मिन् पाठे निरूपयिष्यन्ते अन्ते च अस्मिन् पाठे ये अंशाः विचारयिष्यन्ते तेषां सर्वेषां संग्रहरूपेण पाठस्य सारः इति तत्र निरूप्यन्ते समासादौ न जहत्स्वार्था वृत्तिः इति नागेशोपाध्यायस्य मतं नाम समासादौ जहत्स्वार्था वृत्तिरेव इति दीक्षितादीनां मतं न जहत्स्वार्था वृत्तिः किन्तु अजहत्स्वार्था वृत्तिरेव इति तदिदानीं निरूप्यते जहत्स्वार्था वृत्तिः पदानाम् आनर्थक्यम् इति तु न युक्तम् नाम दीक्षितादिभिः किमुक्तं जहत्स्वार्था वृत्तिरेव समासादौ आश्रियते नाम तत्र समासे श्रूयमाणानां पदानां सर्वात्मन अनर्थक्यमेव समुदायस्य अर्थवत्वम् इति यत् प्रतिपादितं तत् न युक्तं कुतः महाबाहुः सुपन्थाः इत्यादौ आत्वाद्यनापत्तेः अर्थवत्वे भूतपूर्वगत्याश्रयणं तु सत्यां गतौ अयुक्तं तदुक्तं वृद्धैः जहत्स्वार्था तु तत्रैव यत्र रूढिर्विरोधिनी इति अवयवार्थविरुद्धः यत्र समुदायार्थः तत्रैव सा नाम जहत्स्वार्थ इत्यर्थः यथा गौरमुख कृष्णसर्पादौ इति नागेशोपाध्यायस्य पंक्तयः विवरणं दीयते समासादौ जहत्स्वार्था वृत्तिरेव समुदाये एव शक्तिः राजपुरुषः इत्यादौ पूर्वावयवस्य राज्ञः इत्यस्य वा उत्तरावयवस्य पुरुष इत्यस्य वा अर्थवत्वं नास्ति एतावता अवयवाः निरर्थकाः एव अत्र दृष्टान्तः तैः उक्तः यथा वृषः इति शब्दः वर्तते धर्मपर्यायः अयं शब्दः किन्तु वृषभः इत्यत्र यः वृषशब्दः श्रूयते तस्य तु अर्थवत्वं नास्ति एवं एतावत् किं एवं पदे वर्णाः इव समासादौ पदानि अनर्थकान्येव यथा घटादयः शब्दः घटादीनि पदानि श्रूयन्ते तत्र समुदायस्य अर्थवत्वं वर्तते किन्तु एकैकस्य वर्णस्य अर्थवत्वं यथा नास्ति एवं समासादौ नाम कृतति समासः तत्र यावन्ति पदानि श्रूयन्ते तेषां सर्वेषाम् अनर्थक्यमेव समुदायस्य अर्थवत्वम् अतः समासनिष्ठ विशिष्टशक्त्यैव राजविशिष्टपुरुषभानं वाक्ये तु पदानि अर्थवन्ति भवन्ति राज्ञः पुरुषः यूपाय दारु शङ्कुलया खण्डः इत्येवं तत्र तु विग्रहवाक्ये तु पदानि अर्थवन्ति भवन्ति समुदाये यदि शक्तिः न अवयवेष्वेव शक्तिः इत्युच्यते तर्हि राज इति अवयवस्य अर्थः वर्तते पुरुष इत्यवयवस्य अर्थः वर्तते राजपुरुष इति समुदायः वर्तते तस्य अर्थवत्वं नास्ति चेत् तर्हि प्रातिपदिकत्वाभावः अतः समुदाये शक्तेरभावे वाक्ये इव समासे इव राजपुरुषादौ राज्ञि रुद्धस्य इत्यादि विशेषण अन्वयापत्तिः इति किञ्च अन्यः दोषः तैः उक्तः यदा यथा वाक्ये पदानाम् अर्थवत्वम् एवं समुदायेपि नाम समासादिवृत्तौपि अर्थवत्वम् अस्ति चेत् तर्हि
राज्ञी नाम राजपुरुष इत्यत्र राज्ञी वृद्धस्य इत्यादीनां विशेषणम् अन्वयः अनभीष्टः अन्वयः प्राप्नोति इति। अत्र कैयटः वृत्तौ विशिष्ट एव अर्थः राजपुरुषाभ्याम् अभिधीयते इति कैयटपङ्क्तिरपि तेषां प्रमाणतया स्वीकृता। अत्र परः न विशिष्टः नाम परार्थाभिधानं वृत्तिः इत्युक्तं। परः नाम विशिष्टः, अर्थः परार्थः, परश्चासौ अर्थश्च परार्थः। तदभिधानं यत्र नाम परार्थाभिधानं यत्र शक्त्या सा वृत्तिः इति परार्थाभिधानं वृत्तिरित्यस्य अर्थः स्वीक्रियते। एतावत् एतेषाम् आशयस्य सारः कः इत्युक्ते वृत्तौ जहर्सार्था वृत्तिरेव स्वीक्रियते। पदानाम् अवयवानां पदेषु अवयवानाम् अर्थवत्वं न कदापि अस्त्येव समुदायस्य अर्थवत्वम् इति। समुदाये शक्तिः न स्वीक्रियते चेत् तेषामेव मतम् अनुवर्तते। राजपुरुषादीनाम् अर्थवत्वाभावेन नाम राजपदार्थस्य अर्थः वर्तते, पुरुषपदार्थस्य अर्थः वर्तते, समुदायस्य अर्थवत्वाभावेन प्रातिसंज्ञा नास्ति। अर्थवतः एव प्रातिसंज्ञा। इदानीम् अवयवानामेव अर्थवत्वं, समुदायस्य अर्थवत्वं नास्ति चेत् प्रातिपदिकत्वं नास्ति। प्रातिपदिकत्वाभावे सुबादीनाम् उत्पत्तिर्न स्यात्। भोः अर्थवदधातरप्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिसंज्ञा वक्तव्या चेत् अर्थवत्वम् अपेक्षितम्। अस्माभिस्तु राजपुरुषादौ कृतध्यतसमासाश्च इति सूत्रेण प्रातिसंज्ञा उच्यते। अतः अर्थवत्वस्य का अपेक्षा इति चेत् समाधानम् उच्यते अर्थवधातरप्रत्ययः प्रातिपदिकम् इत्यस्मात् सूत्रात् कृतध्यतसमासाश्च इति सूत्रे अर्थवत् पदम् अनुवर्तते। अतः अत्रापि अर्थवान् यः समासः इत्युक्ते इदानीं भवतां मते नाम अर्थवत् नाम समुदायस्य अर्थवत्वं नास्ति, अवयवानि अर्थवत्वं राजपुरुष समुदायस्य अर्थवत्व अभावेन प्रातिपदिकत्वाभावे सुबाम् अनुत्पत्तिः। किञ्च अन्योपि दोषः उच्यते। प्रत्ययानां प्रकृत्यर्थान्वितस्वार्थबोधकत्वम् इति कश्चन नियमः वर्तते। नाम प्रत्ययाः कुत्र अन्वयं प्राप्नुवन्ति इति चेत् प्रकृत्यर्थान्वितस्वार्थबोधकत्वं प्रत्ययानां भवति इति नियमः वर्तते। सः नियमः कदा भवति इत्युक्ते समुदायस्य अर्थवत्वे। तदनुसारेण चित्रगुमानया बहुव्रीहि समासः। चित्राः गावः यस्य सः चित्रगुः तम् आनया इत्यस्मिन् अर्थे बहुव्रीहि समासः चित्रगुमानया इति वाक्यं। चित्रगुम् कर्मणि द्वितीय कर्मत्वाद्यनन्वयापत्तिः। यतोहि चित्रगु इति समुदायात् द्वितीया विभक्तिः क्रियते चेत् कर्मसंज्ञा निमित्तिका द्वितीया विभक्तिः तत्र प्रवृत्ता। इदानीं भवदुक्तरीत्या समुदायस्य नाम प्रत्ययानां प्रकृत्यर्थान्वितस्वार्थबोधकत्वं नास्ति, समुदायस्यैव इत्युक्ते तर्हि कर्मत्याद् अन्वय अनापत्तिः। विशिष्टोत्तरमेव प्रत्ययोत्पत्तिः। चित्रु इति समुदायात् परमेव प्रत्ययोत्पत्तिः। अतः विशिष्टस्यैव प्रकृतित्वं भवति। प्रत्ययविधान अवधित्व स्वरूप प्रकृतित्वं समुदाये एव वर्तते। अं सोजसमणितसूत्रेण विधीयमानः अं प्रत्ययः चित्रगु इति समुदायादेव भवति, न तु चित्रगु समुदाय घटकः यः चित्रशब्दः तद्घटकः यः गु इति शब्दो वा तस्मात् न। किं तर्हि प्रत्ययविधान अवधित्व स्वरूप प्रकृतित्वं समुदाये एव वर्तते। उत्तरपदे तु तत्र प्रत्ययविधानवधि स्वरूप प्रकृतित्वम् उत्तरपदे नास्ति, समुदाये वर्तते। अतः प्रत्ययार्थ अनन्वयापत्तिः। केषां मते ये तु अवयवानाम् अर्थवत्वं स्वीकुर्वन्ति तेषां मते अयं दोषः वर्तते। नागेशोपाध्यायः वदन्ति भोः वाक्ये तत् पदनिष्ठशक्तेः त्यागे न मानम्। वाक्ये राज्ञः पुरुषः इत्यत्र तत्तद् नाम राजपदनिष्ठा या शक्तिः पुरुषपदनिष्ठा या शक्तिः तस्याः शक्तेः त्यागे प्रमाणं नास्ति। अतः तद्वाक्यमेव समाश्रित्य समासः निष्पन्नः इति हेतोः अवयवशक्ति
शक्ति सहकृत समुदाय शक्तिः नाम समुदाय शक्तिः नास्ति इति नोच्यते वर्तते एव किन्तु अवयव शक्ति सहकृत समुदाय शक्त्या विशिष्टस्य उपस्थितिर्भवति किंच दीक्षितादीनां मते दोषः प्रतिपाद्यते एतैः ज्वहस्वार्थायां वृत्तौ बौद्धैः किमुच्यते समासाद वृत्तौ जहस्वार्थाय तर्हि महाबाहुः नाम महांश्चासो बाहुश्च महाबाहुः इति कर्मधारय समासः अत्र महत् सु बाहु सु इति स्थिते कर्मधारय समासः स्वीक्रियते प्रातिसंज्ञा भवति सुब्लुग् भवति महत् बाहुः इत्यत्र यः पूर्वपदे तकारः वर्तते तत्र आन् महतः समानाधिकरण जातीययोहित सूत्रेण तकारस्य स्थाने आकारादेशः विधीयते अनन्तरं मह सवर्णदीर्घे कृते महाबाहुः इति इष्टम् इदानीं जहत्स्वार्थावृत्तिः भवद्भिः स्वीक्रियते चेत् नाम सर्वात्मना पूर्वपदार्थस्य त्यागः तथा च आन् महतः समानाधिकरण जातीययोहित सूत्रेण किमुच्यते नाम महाबाहुः इत्यादिषु समासेषु यः अवयवः महत् इति शब्दः वर्तते तत्र अन्त्यस्य आकारः इति इदानीं भौतिकरीत्या अवयवानाम् अर्थवत्व अभावे आत्वं न स्यात् एवमेव सुपन्थाः इति वर्तते शोभनश्चासौ पन्थाः सुपन्थाः केवलं पथिन् शब्दं स्वीकुर्मश्चेत् तत्र सुप्रत्यये सति पथिमुत्रिभुक्षामात् इति सूत्रेण पथिन् शब्दे नकारस्य स्थाने आत्वं विधीयते शोभनः पन्थाः सुपन्थाः इत्यत्र सुपथिन् इत्यः समुदायः स्वीकृतः भवतां दीक्षितादीनां मते सुपथिन् इति समुदायः एव अर्थवान् तत्र केवलं पथिन् शब्दस्य अर्थवत्वं नास्ति तथा च अर्थवत्व अभावेन पथिमुत्रिभुक्षामात् इति सूत्रेण यतोहि अर्थवद्ग्रहणेन अनर्थकस्य अनर्थक्यात् नाम सुपथिन् इत्यस्य अर्थवत्वं समुदायस्य वर्तते किन्तु तद् घटकस्य अवयवस्य पथिन् शब्दस्य अर्थवत्व अभावेन अत्र पथिमुत्रिभुक्षामात् सूत्रेण आत्मं न स्यात् भोः आत्ममत्र भवत्येव कथमित्युक्ते भूतपूर्वगत्या अत्र अर्थवत्वं समाश्रित्य उभयत्रापि महाबाहुः इत्यत्र आन्महतः समानग्रहणजातीयसूत्रेण आत्वं क्रियते एवं सुपथिन् इत्यत्र नाम सुपन्थाः इत्यत्रापि सुपथिन् शब्दे नकारस्य आत्मं कथं क्रियते इत्युक्ते इदानीम् अर्थवत्वाभावेपि समासात् प्राक् नाम भूतपूर्वगत्या तेषाम् अर्थवत्वम् आश्रित्य अत्र उभयत्र आत्मं क्रियते अतो न दोषः इति चेत् भूतपूर्वगतिः इति यद्वर्तते अगतिकगतिः यत्र क्वापि अन्या गतिः नास्ति चेत् तदानीम् इदं प्रमाणते भूतपूर्वगत्या इति भूतपूर्वगतिन्यायः तदानीं स्वीकर्तव्यः अत्र तु अन्या गतिः वर्तते का सा गतिः इत्युक्ते अजस्वार्थावृत्तेः समाश्रयणरूपा गतिः वर्तते इति हेतोः अत्र भूतपूर्वगत्या आत्मं भवति इति वक्तुं न शक्यम् अतः अत्र समासाद् वृत्तौ अजस्वार्थावृत्तिरेव स्वीक्रियते जहत्स्वार्थावृत्तिः नास्ति न इति न किन्तु अस्ति नेति न कुत्र इत्युक्ते रथन्तरादिषु पूर्वमुक्तं वस्तुतः रथेन तरतीति नाम रथोपपदपूर्वका तृप्लवनतरण इत्यस्मात् धातोः अच् प्रत्यये अनन्तरं मुमागम इत्यादि रथन्तर इति शब्दः निष्पन्नः किन्तु तत्र रथन्तर इत्युक्ते रथेन तरति यः पुरुषः इत्यर्थः नास्ति सर्वात्मना अर्थस्य त्यागः रथन्तरं सामविशेषः इति समुदायस्य तत्र अर्थोऽर्थः अतः जहस्वार्थ रथन्तरादिषु शब्देषु तत्र भवति अत एव उक्तं जहस्वार्थादु तत्रैव यत्र रूढिर्विरोधिनी इति अवयवार्थविरुद्धः यत्र समुदायार्थ एव तत्र जहस्वार्थावृत्तिः समाश्रियते इति तदर्थः यथा अन्योपि दृष्टान्तः दीयते गौरमुखः इति वर्तते नाम कृकलासः इति कोशः तत्र कश्चन पक्षी विशेषः जन्तुविशेषः कृष्णसर्पः द्विमुखः सर्पः कृष्णसर्पः इत्युक्ते कृष्णश्चासौ सर्पः यः सर्पः कृष्णवर्णः इति अर्थः नास्ति किं तर्हि द्विमुखः कश्चन सर्पविशेषः यस्य
द्वे मुखे भवतः सः सर्पः। एवं गौरमुख इत्यत्र गौरं मुखं यस्य सः इत्यर्थः नास्ति। गौरमुखे इति कश्चन पक्षिविशेष कुरकलासः इति। अत्र गौरमुख इत्यत्र गौरपदस्य अर्थः नास्ति, मुखपदस्यापि अर्थः नास्ति, समुदाये अर्थमञ्जः स्वार्थः वर्तते। एवं कृष्णसर्पः इत्यत्र कृष्णशब्दस्यापि अर्थः नास्ति, सर्पशब्दस्यापि अर्थः नास्ति, समुदायस्य अर्थत्वं द्विमुखः सर्पः इत्यस्मिन् अर्थे। अतः रथन्तरम् इति यत् पदं वर्तते, गौरमुखे इत्यत् पदं वर्तते, कृष्णसर्प इति यत् पदं वर्तते, यत्र समुदायार्थस्यैव प्रतीतिः तत्र अवयवार्थस्य प्रतीतिर्नास्ति, तत्रैव जहस्वार्थः वृत्तिराश्रीयते। राजपुरुषादौ वृत्तौ तु अजहस्वार्थ एव इति नागेश उपाध्यायस्य सिद्धान्तः। एतावता इदं तु सिद्धान्तितं नागेशोपाध्यायैः राजपुरुषादिषु समासेषु अथवा पञ्चसु वृत्तिषु अजहस्वार्थवृत्तिरेव समाश्रीयते, न कदापि जहस्वार्थवृत्तिः इति व्यवस्थापितम्। अनन्तरम् अन्यः विषयः, परिभाषासूत्रमिदं भवति समर्थः पदविधिः इति। पूर्वम् उपोद्घातकथनवेलायां दिनद्वयात् प्राक् पाठनवेलायां स्थूलतः अस्माभिः इदम् उक्तं। सम्प्रति शेखरकाराणां पङ्क्तिभिः इदं प्रतिपाद्यते। परिभाषेयं नाम समर्थः पदविधिः इति परिभाषेयं। सा च पदविधिरिति सूत्रस्वरसात् समासे अंगुले संगः इत्यादौ समासग्रहणात् च गतिर्गतौ इति सूत्रे पदस्यैत्यधिकारा समर्थपरिभाषोपस्थितेः इति कैयटस्वरसात् च पदत्वेन सुबन्तत्वेन वा यत्र साक्षात् उद्देश्यता तत्रैव प्रवर्तते। तेन अन्यारादितरर्थे दिक्शब्दांचोत्रपदाजाहियुक्ते इत्यादौ नास्याः प्रवृत्तिः, अस्याः परिभाषायाः प्रवृत्तिर्नास्ति इति मूलपङ्क्तयः। समर्थसूत्रं नाम समर्थपदिसूत्रम् अधिकारसूत्रम् इति स्वीक्रियते चेत् स्वरितगुणयुक्तं समर्थग्रहणं कर्तव्यं। नाम स्वरितेन अधिकारः, अस्य सूत्रस्य अधिकारत्वं कदा भवति इत्युक्ते स्वरितस्वरयुक्तं पदं तत्र भवति चेत्। अतः समर्थपदम् इति वर्तते, तत्र स्वरितस्वरः कर्तव्यः इति एकः अंशः। तेन स्वरितेनाधिकारः इति योगे योगे उपतिष्ठते, सर्वत्र तद्निर्देशः सत्यं। किञ्च नाम स्वरः नाम स्वरितस्वरः कर्तव्यः इति एकः विषयः। किञ्च उत्तरे समासविधायकानां पदविधित्व अव्यभिचारात् पदग्रहणं व्यर्थम्। यतोहि यदि इदम् अधिकारसूत्रं भवति चेत् उत्तरेषु सूत्रेषु इदम् अधिक्रियते एव, तर्हि पदविधित्व अव्यभिचारात् क्वचित् पदग्रहणं कृतं क्वचित् सूत्रेषु तस्य आवश्यकता नास्त्येव। अतः नेदम् अधिकारसूत्रं, यथा उदाहरणं समासे अंगुले संगः इति वर्तते। वस्तुतः यदि इदम् अधिकारसूत्रं स्यात् तत्र समासपदम् अधिक्रियते, पुनः समासे अंगुले संग समास इति पदस्य व्यर्थता एव स्यात्। अतः अयं पक्षः न सूत्रकारसम्मतः। कः पक्षः? इदम् अधिकारसूत्रमिति पक्षः सूत्रकाराणां तत्र सम्मतः नास्ति। किञ्च पदविधि इति शब्दग्रहणात् इयं परिभाषा एव। किञ्च अपरोपिदोषः, अधिकारशास्त्रस्य कः स्वभावः इत्युक्ते स्व अव्यवहितेषु प्रकरणेषु उपस्थितिः अथवा स्व अव्यवहितेषु सूत्रेषु उपस्थितिः। नाम स्वस्थले वाक्यार्थबोध अजनने सति स्व अनन्तरवर्तिषु वाक्यार्थबोधजनकत्वम् इति। इदानीं व्यवहिते नाम अव्यवहिते प्रवर्तते। अव्यवहितसमासप्रकरणे अस्य उपस्थितावपि व्यवहितं प्रकरणं भवति कृत्प्रकरणं, तत्र अस्य प्रवृत्तिर्न स्यात् व्यवहितत्वात्। किञ्च अस्मात् सूत्र समर्थपदिसूत्रात् प्राक् एकशेषप्रकरणं वर्तते, तत्रापिदं नोपतिष्ठेत। अतः नेदम् अधिकारसूत्रं किन्तु परिभाषासूत्रमेव इति नागेशोपाध्यायैः दृढं व्यवस्थापितम्। किञ्च
पूर्वम् इदमुक्तमेव समासे अंगुले संगै सूत्रे समासग्रहणम् अस्य परिभाषात्वे मानम् अंगुली शब्दात् परस्य संगस्य नाम अंगुली इति शब्दः तस्मात् शब्दात् परः संग इति शब्दः तत्र विद्यमानस्य सकारस्य स्थाने मूर्धन्यः यथा अंगुलिशङ्गः इति भवति व्यस्ते तु अंगुलेः संगः तत्र सूत्रं समासे अंगुले संगः समासे एव षत्वं व्यस्ते तु नास्ति अंगुलेः संगः यदि इदम् अधिकारसूत्रं स्यात् बहुप्रकरणव्यवधानात् उपस्थित्या व्यस्ते षत्ववारणाय समासग्रहणचरितार्थतया निरुक्तार्थज्ञापकत्वं न घटते नाम व्यस्ते प्राप्नोति तद्वारणार्थं समासे इति इदं कदा भवति इत्युक्ते परिभाषासूत्रत्वे एव घटते एवम् ओत्वोष्ठयोः समासे वा इति वार्तिकं तत्रापि ओत्वोष्ठयोः समासे वा अत्र समासग्रहणं किं सूचयति तद् व्यस्ते तु न इति अतः समासग्रहणादपि अयमर्थः लभ्यते कः अर्थः इत्युक्ते इदं परिभाषासूत्रमेव तदेव तत्र उच्यते व्यस्ते स्थूलौ तु तवौष्ठः इत्यत्र पररूपवारणाय समासे इत्युक्तम् अत्रापि परिभाषासूत्रत्वे एव इदं घटते इत्यन्वयः किञ्च गतिर्गतौ इत्यनुदात्तविधायकसूत्र भाष्ये कैयटपङ्क्तिः स्पष्टतया वर्तते कथमित्युक्ते पदस्य इत्यधिकारात् पदविधित्वात् समर्थ परिभाषोपस्थानात् एतद्विशेषलाभः इति गतिर्गतविधसूत्र भाष्यव्याख्यावसरे कैयटोपाध्यायैः इदमुक्तं तत्र समर्थपरिभाषोपस्थानात् इति समर्थः पदः इत्यत्र परिभाषात्वं तैः अंगीकृतमित्यत्र इदं वचनं प्रमाणम् एतावत् इदं परिभाषासूत्रमेव इति व्यवस्थापितम् अनन्तरम् एकार्थी भावः कुत्र भवति समाससंज्ञात् परं भवति वा नो चेत् विग्रहवाक्यदशायामेव भवति वा इत्युक्ते अलौकिकविग्रहवाक्यदशायामेव एकार्थी भावः इत्यंशः इदानीं निरूप्यते एकार्थी भावश्च अलौकिकविग्रहवाक्ये एव कल्प्यते यथा दृष्टान्तः यथा शत्रादौ द्वितीया सामानाधिकरण्यं दृष्ट्वा लकारेपि तत्कल्पना तथा अन्यपदार्थे समर्थः चार्थे इत्यनुवादबलात् अस्य तत्र कल्पना तथा च शत्रुविधायके भाष्यं लस्य अप्रथमासामानाधिकरण्येन अर्थेन आयोगात् आदेशानुपपत्तिस्तस्य क्वापि प्रयोगाभावात् इत्याशङ्कायाम् आदेशसामानाधिकरण्यं दृष्ट्वा अनुमानात् गन्तव्यं प्रकृतेरपि तद्भवति इति एताः पङ्क्तयः अलौकिकविग्रहवाक्ये एव एकार्थी भावः इति वक्तव्यम् इति सूचयन्ति एकार्थी भावः अलौकिकवाक्ये एव कल्प्यते नाम राजन्नस्पुरुषासु इति अलौकिकविग्रहवाक्यं वर्तते तत्रैव सामर्थ्यं न तु समाससंज्ञायाम् अत्र भाष्यकारैः दृष्टान्तः दत्तः वर्तमाने लट् इति सूत्रं तेन सूत्रेण विहितः यः लड्लकारः तस्य स्थाने अप्रथमासामानाधिकरण्ये लटः शत्रुशान च वप्रथमासमानाधिकरणे इति सूत्रेण शत्रुशानचौ आदेशत्वेन विहितो लटः स्थाने एतावता किं जातं जावृते श्रूयताम् इमौ आदेशौ कदा प्रवर्तेते इत्युक्ते अप्रथमासामानाधिकरण्ये नाम आदेशौ कस्य स्थाने आगतौ लटः स्थाने आगतौ अतः आदेशयोः अप्रथमासामानाधिकरण्यं यद्वर्तते तत् स्थानिनि लट्टि अपि कल्प्यते अत्र भाष्यं लस्य अप्रथमासामानाधिकरण्येन अयोगात् जाग्रता श्रूयतां लक इदानीं शत्रुशानचोः अप्रथमासामानाधिकरण्यं वर्तते किन्तु शत्रुशानचोः स्थानीयः वर्तते
तस्य प्रथमासामानाधिकरणेन अयोगात् आदेशयोः अनुपपत्तिः यथा अन्यत्र इति। तद् यथा अन्यत्रापि लस्य अप्रथमासामानाधिकरणेन योगो भवति। क्वान्यत्र लङि अपचत् ओदनं देवदत्तः इति। अपचत् ओदनं देवदत्तः इति किं जातं? प्रथमासामानाधिकरण्यं वर्तते। जाग्रते श्रूयताम्। यतः प्रथमासामानाधिकरण्यं वर्तते अतः अत्र शत्रुशानः न भवतः इति। किन्तु सूत्रकारैः किमुक्तं? प्रथमासामानाधिकरण्यं कुत्र इत्युक्ते आदेशयोरेव, स्थानिनि तु नास्ति। अतः अन्यत्रापि लस्य अप्रथमासामानाधिकरणे योगो न भवति। क्वान्यत्र इत्युक्ते लङि अपचद् ओदनं देवदत्तः इति। अनेन किं ज्ञायते इत्युक्ते आदेशयोः अप्रथमासामानाधिकरणम् अस्ति इत्युक्ते स्थानिनि लटि अपि यथा कल्प्यते तद्रीत्या समासः इति यः राजपुरुषे इति वर्तते अत्र विद्यमानः एकार्थी भावः विग्रह अलौकिकविग्रहवाक्येऽपि कल्प्यते इति नागेशोपाध्यायस्य आशयः। अत्र कैयटः सिद्धानां शब्दानाम् इदम् अन्वाख्यानं प्रवृत्तम् एवमेव किल। नाम व्याकरणशास्त्रस्य कर्तव्यं किम् इत्युक्ते सिद्धानां शब्दानाम् अन्वाख्यानं। पचन्तं देवदत्तम् इति प्रयोगदर्शनात् स्थानिनोऽपि लटः प्रक्रियार्थं विहितस्य अप्रथमासामानाधिकरणम् अनुमीयते इत्यर्थः इति कैयटेन सुष्ठूक्तम्। अनेन प्रक्रियार्थं कल्पितानाम् अबोधकत्वं दर्शयति। प्रक्रियार्थं कल्पिताः ये भवन्ति तेषाम् अबोधकत्वमेव। इत्थम् अलौकिकविग्रहवाक्यदशायामेव एकार्थी भवः कल्प्यते इति स्पष्टमेव लभ्यते। अनन्तरं सूत्रसार्थक्यं नाम समर्थः पदविधिः सूत्र नास्ति चेत् को दोषः? समर्थः किं? शेखरपङ्क्तयः पश्य कृष्णं श्रितो रामं मित्रः अत्र कृष्णश्रितयोः सम्बन्धाभावेन एकोपस्थित्यजनकत्वं। नाम अत्र वाक्यं कथं वर्तते? समर्थः किम् इति व्याख्यातारः वदन्ति प्रधानपर्यनुयोगद्वारेण सूत्रस्यैव आक्षेपः। नाम समर्थः किम् इत्युक्ते प्रधानपर्यनुयोगद्वारेण समर्थः पदविधि सूत्रं किमर्थम् इत्येव तत्र आक्षेपस्य आशयः। यद्यपि अनेन सामर्थ्यं न विधीयते, नाम समर्थः पदविधिः इति सूत्रेण सामर्थ्यं न विधीयते, न हि स्वतः असमर्थस्य सामर्थ्यं वचनेन कर्तुं शक्यते। किन्तु पदविधौ सामर्थ्योपस्थानार्थत्वात् समर्थपदस्य प्राधान्यमुच्यते। नाम पदविधिषु सामर्थ्यम् अस्ति चेत् तत् समर्थपदस्यापि तत्र प्राधान्यम् इत्युच्यते। एतत् सूत्राभावे यदि इदं सूत्रं नास्ति तर्हि द्वितीया विभक्त्यन्तं पदं श्रितादिभिः समस्यते इति सूत्रं। यथा द्वितीया श्रितातीत गतात्यस्तप्राप्तापन्नैः इति सूत्रं। यथा कृष्णं श्रितः कृष्णश्रितः उदाहरणम्। इदानीं यदि समर्थः पदवी सूत्रं नास्ति द्वितीयान्त मात्रं यत्किञ्चित् द्वितीयान्त नाम सामर्थ्याभावेऽपि इत्यर्थः श्रितादिभिः समस्येत। तथा च पश्य कृष्णम् एकं वाक्यं समाप्तं। श्रितो रामं मित्रः, मित्रः रामं श्रितः इति पृथक् वाक्यं, किन्तु कृष्णं द्वितीयान्तं वर्तते। श्रितः इति पदं श्रुति हेतोः अत्रापि द्वितीयाश्रितातीदित्यादिना सूत्रेण कृष्णं श्रितः कृष्णश्रितः इत्यत्र यथा द्वितीया तत्पुरुषसमासः सम्पन्नः तद्वत् पश्य कृष्णं श्रितो रामं मित्रः इत्यत्रापि द्वितीया तत्पुरुषापत्तिः। अतः अस्माभिः किमुच्यते? इदं सूत्रं स्वीक्रियते चेत् उभयोः परस्परं यत्र सम्बन्धः वर्तते तद् यथा कृष्णं किं श्रितः श्रितः कं कृष्णं तत्र समासः भवति। किन्तु पश्य कृष्णम् इति पृथग् वाक्यं, श्रितो रामं मित्रः इति पृथग् वाक्यम्। अत्र परस्परं
कृष्णशब्दार्थस्य द्वितीयाभक्तन्तस्य शरीरशब्दार्थस्य परस्परसम्बन्धो नास्ति इति हेतोः सामर्थ्याभावात् समासः न प्रवर्तते। अतः एतादृशस्य प्रयोजनसिद्ध्यर्थम् इदं सूत्रम् इति नागेशोपाध्यायेन वर्णितम्। एतावत्पर्यन्तं शेखरे केवलम् एकम् उदाहरणं दत्तं। भाष्यं पश्यामश्चेत् समग्रतया विशिष्य नाम विशेषरूपेण अस्य सूत्रस्य सार्थक्यं दर्शितं। तत् इदानीं भाष्यस्थाः पङ्क्तिः पश्यामः। अथ समर्थग्रहणं किमर्थम् इति प्रश्नः। अत्रापि एवमेव, नाम समर्थग्रहणं किमर्थम् इत्युक्ते समर्थः पदवीति सूत्रं किमर्थम् इति प्रश्नः। तदानीं समाधानमुक्तं वक्ष्यति द्वितीया श्रितादिभिः समस्यते, नाम द्वितीया श्रितातीतगतात्यस्तप्राप्तापन्नैः इति सूत्रेण द्वितीया भक्त्यन्तं श्रितादिभिः समस्यते इति वक्ष्यति सूत्रकारः वक्ष्यति। यथा कृष्णं श्रितः कृष्णश्रितः नरकं श्रितः नरकश्रितः इति। समर्थग्रहणं यदि नास्ति, नाम इदं सूत्रं नास्ति चेत् पश्य देवदत्त कष्टं श्रितो विष्णुमित्रः गुरुकुलम् इत्यत्रापि स्यात्। अत्रापि पूर्वदेव भो देवदत्त कष्टं पश्य तावता वाक्यं समाप्तं। विष्णुमित्रः गुरुकुलं श्रितः इति पृथग् वाक्यम्। अत्र वस्तुतः कष्टमि द्वितीयाभक्तन्तस्य श्रितपदार्थेन वस्तुतः सम्बन्धः एव नास्ति। अत्रापि कदाचित् समासः प्राप्नुयात्। तद्वारणार्थं समर्थग्रहणं। समर्थग्रहणं किमर्थं? पश्य देवदत्त कष्टं श्रितो विष्णुमित्रः गुरुकुलम्। अत्र द्वितीया तत्पुरुषः न भवति। एवम् अत्रापि वक्ष्यति इति अन्वयः कर्तव्यः। तृतीया तत्कृतार्थेन गुणवचनेन, नाम तृतीया भक्त्यन्तं गुणवाचकेन तत्कृतार्थेन गुणवाचनेन समस्यते इति। यथा उपादानविकलः उपादानेन विकलः उपादानविकलः। शङ्कुलाखण्डः शङ्कुलया खण्डः शङ्कुलाखण्डः। अत्र शङ्कुलया खण्डः इत्यत्र तृतीया तत्कृतार्थेन गुणवचनेन इति सूत्रेण तत्र तृतीया तत्पुरुषः विधीयते। समर्थग्रहणं किं? यदि इदं सूत्रं नास्ति चेत् त्वं तिष्ठ शङ्कुलया इति पृथग् वाक्यं। खण्डो धावति मुसलेन इत्यपरं वाक्यम्। अत्रापि शङ्कुलया इति तृतीयान्तं वर्तते, एवं खण्डः इति तत्र वर्तते हेतोः गुणवचनेन समासे अत्रापि समासः स्यात् इति दोषः। अतः एतद्वारणार्थं सूत्रम् आवश्यकम्। एवं वक्ष्यति चतुर्थी, नाम चतुर्थी तदर्थार्थ बलिहित सुखरक्षितैः इति। यथा गोभ्यः हितं गोहितम् इति। हितशब्दः श्रूयते, गोभिः चतुर्थी विभक्ति बहुवचनान्तं। गोभ्यः हितं गोहितं चतुर्थी तत्पुरुषः त्रिष्टः जातः। इदानीं यदि इदं सूत्रं नास्ति चेत् सुखं गोभ्यः हितं देवदत्ताय सुखं गोभ्यः वाक्यं समाप्तं। हितं देवदत्ताय अत्रापि चतुर्थी विभक्त्यन्तस्य पार्श्वे हित इति पदं वर्तते हेतोः चतुर्थी विभक्त्यन्तं हितादिभिः समस्यते इति अत्रापि समासः स्यात्। तद्वारणाय इदं सूत्रम् आवश्यकम्। एवं पंचमी भयेन इति सूत्रं। पंचमी विभक्त्यन्तं पदं भय इति पदेन समस्यते। यथा वृकात् भयं वृकभयम् इत्युदाहरणम्। यदि समर्थसूत्रं नास्ति गच्छत्वं मा वृकेभ्यः भयं देवदत्ता यज्ञदत्तस्य इति वस्तुतः वाक्यद्वयं। वृकेभ्यः त्वं मा गच्छ इत्येकं वाक्यं। देवदत्तात् यज्ञदत्तस्य भयम् इत्यपरं वाक्यं। किन्तु वृके पात्र पश्यामश्चेत् गच्छत्वं मा वृकेभ्यो भयं देवदत्तेतर वृकेभ्यः पंचम्यन्तं श्रूयते, भयपदं तु श्रूयते हेतोः अत्रापि पंचमी भयेन सूत्रेण पंचमी तत्पुरुषः समासापत्तिः। तद्वारणाय समर्थः पदी सूत्रम् आवश्यकम्। एवं षष्ठी इति सूत्रं। षष्ठ्यन्तं सुबन्तेन सह समस्यते। यथा राज्ञः पुरुषः राजपुरुषः इति। समर्थग्रहणं किमर्थं? भार्या राज्ञः पुरुषो देवदत्तस्य राज्ञः इति षष्ठ्यन्तं वर्तते, पुरुष इति सुबन्धं वर्तते इति हेतोः अत्रापि राजपदार्थेन सह पुरुषपदार्थस्य समासः स्यात्। तद्वारणार्थं समर्थः पदी सूत्रम् अत्र स्वीकृतम्। एवं सप्तमी शौण्डैः इति सूत्रं। सप्तमी विभक्त्यन्तं शौण्डादिगणपटते सह समस्यते। यथा अक्षेषु शौण्डः अक्षशौण्डः इत्युदाहरणम्। इदानीं
सप्तमी विभक्त्यन्तं शौण्डादिगणपतिः सह समस्यते इत्युक्ते कुशलो देवदत्तः अक्षेषु इत्येकं वाक्यं। शौण्डः पिबति पानागारे द्वितीयं वाक्यम्। अत्र दोषः कः इत्युक्ते अक्षेषु सप्तम्यन्तं वर्तते, शौण्डः इति शौण्ड इति शब्दः वर्तते हेतोः सप्तमी शौण्ड इति सूत्रेण अत्रापि समासः आपद्येत। तद्वारणार्थं समर्थपदिसूत्रमाश्रयते चेत् यद्यपि सप्तम्यन्तं वर्तते शौण्डशब्दः वर्तते तु उभयोः परस्परं सम्बन्धः नास्ति इति हेतोः सामर्थ्याभावात् अत्र समासः न प्रवर्तते। अतः एतादृशानां प्रयोजनानां सिद्ध्यर्थं समर्थपदिसूत्रस्य आवश्यकता अस्ति इति भाष्यकारैः महता विस्तरेण प्रतिपादितम्। अनया रीत्या अस्मिन् पाठे समासादौ नाम कुर्तद्धित समासैकशेष सनाद्यन्तधातुवृत्तिषु जहत्स्वार्थैव वृत्तिः इति दीक्षितादीनां यन्मतं तन्निराकरणपूर्वकम् अजस्वार्थावृत्तरेव अत्र समाश्रीयते इति नागेशोपाध्यायस्य सिद्धान्तः। अजस्वार्थायामेव महाबाहुः सुपन्थाः इत्यादौ आत्मं सिद्ध्यति इति अजस्वार्थपक्षः समर्थितः। किञ्च अवयवार्थविरुद्धः समुदायार्थः यत्र भवति तत्रैव जहस्वार्थावृत्तिः समाश्रीयते, यथा गौरमुखः कृष्णसर्पः इत्यादिषु स्थलेषु इति निरूपितम्। अनन्तरम् इदं परिभाषासूत्रं भवति, समर्थः पदविधिः इति न त्वधिकारसूत्रम्। अस्य सूत्रस्य परिभाषात्वे प्रमाणं भवति समासे अङ्गुले संग इति सूत्रे समासग्रहणम्, ओत्वोष्ठयो समासे वा इति वार्तिके समासग्रहणं, तदनन्तरं कैयटोपाध्यायस्य पङ्क्ति समर्थपरिभाषया इति पङ्क्तिश्च अत्र ज्ञापकं भवति इति। अनन्तरम् एकार्थी भावः कुत्र भवति इत्युक्ते अलौकिके विग्रहवाक्ये एव एकार्थी भावः न तु समासंज्ञायाम् इत्यत्र लटशतृशान च प्रथमा समानाधिकरणे सूत्रस्थं भाष्यं तत्र दृष्टान्तत्वेन प्रदर्शितम्। अनन्तरं महाभाष्यरीत्या अस्य सूत्रस्य प्रयोजनानां विस्तरेण विवरणम् इत्येवमाद्याः अंशाः अस्मिन् पाठे विशदतया पाठिताः इति शम्।